ॐ छाया संज्ञा समेत श्री सूर्यनारायण स्वामिने नमः। ॐ छाया संज्ञा समेत श्री सूर्यनारायण स्वामिने नमः। आदित्य हृदय ततो युद्ध परिश्रान्तम् समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरेन्वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यम् सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व विवस्वन्तम् भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः पितरो वसवः साध्या यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्य
आदित्यः सविता सूर्यः आदित्यः सविता सूर्यः खगः पूषागभस्तिमान् खगः पूषागभस्तिमान् सुवर्णसदृशो भानुः सुवर्णसदृशो भानुः हिरण्यरेतादिवाकरः हिरण्यरेतादिवाकरः हरिदश्वः सहस्राक्षी हरिदश्वः सहस्राक्षी सप्तः सप्तिर्मरीचिमान् सप्तर्मरीचिमान् तिमिरोन्मथनः शम्भुः तिमिरोन्मथनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान् त्वष्टामार्ताण्डांशुमान् हिरण्यगर्भः शिशिरो हिरण्यगर्भः शिशिरो तपनो भास्करो रविः तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदी योगनाथस्तमोभेदी ऋग्यजुस्सामपारगः ऋग्यजुस्सामपारगः घनवृष्टिरपां मित्रो घनवृष्टिरपां मित्रो विन्ध्यवीथीप्लवङ्गमः विन्ध्यवीथीलवङ्गमः आतपीमण्डली मृत्युः आदपीमण्डली मृत्युः पिङ्गळः सर्वतापनः पिङ्गळः सर्वतापनः कविर्विश्वो महातेज कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः नक्षत्रग्रहतारानामधिपो विश्वभावनः तेजसामपि तेजस्वी तेजसामपि तेजस्वी द्वादशात्मान्नमोऽस्तु ते द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये नमः पूर्वाय गिरये पश्चिमे गिरये नमः पश्चिमे गिरये नमः ज्योतिर्गणानां पतये ज्योतिर्गणानां पतये दिनाधिपतये नमः दिनाधिपतये नमः जयाय जय भद्राय जयाय जय भद्राय हर्यश्वाय नमो नमः हर्यश्वाय नमो नमः नमो नमः सहस्रांशो नमो नमः सहस्रांशो आदित्याय नमो नमः आदित्याय नमो नमः नम उग्राय वीराय नम उग्राय वीराय सारङ्गाय नमो नमः सारङ्गाय नमो नमः नमः पद्मप्रबोधाय नमः पद्मप्रबोधाय प्रचण्डाय नमो नमः प्रचण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय ब्रह्मेशानाच्युतेशाय सूर्यायादित्यावर्चसे सूर्यायादित्यावर्चसे भास्वते सर्वभक्षाय भास्वते सर्वभक्षाय रौद्र
रौद्राय वपुषे नमः रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने शत्रुघ्नायामितात्मने कृतघ्नाय देवाय कृतघ्नाय देवाय ज्योतिषां पतये नमः ज्योतिषां पतये नमः तप्तचामीकराभाय तप्तचामीकराभाय वह्नये विश्वकर्मणे वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे रुचये लोकसाक्षिणे नाशयत्येष वैभूतम् नाशयत्येष वैभूतम् तदेव सृजति प्रभुः तदेव सृजति प्रभुः पायत्येष तपत्येष पायत्येष तपत्येष वर्ष्यत्येष गभस्थिभिः वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां फलं चैवाग्निहोत्रिणाम् वेदाश्च क्रतवश्चैव वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च क्रतूनां फलमेव च यानि कृत्यानि लोकेषु यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः सर्व एष रविः प्रभुः येन मापत्सृकृच्छ्रेषु येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव नावसीदति राघव पूजयस्वैनमेकाग्रो पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् जगाम च यथागतम् एतच्छ्रुत्वा महातेज एतच्छ्रुत्वा महातेज नष्टशोको भवत्तदा नष्टशोको भवत्तदा धारयामास सुप्रीतो धारयामास सुप्रीतो राघवः प्रयतात्मवान् राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् परं हर्षमवाप्तवान् त्रिराचम्यशुचिर्भूत्वा त्रिराचम्य शुचिर्भूत्वा
धनुरादाय वीर्यवान् धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् युद्धाय समुपागमत् सर्वयत्नेन महतो सर्वयत्नेन महतो वधे तस्य धृतोऽभवत् वधे तस्य धृतोऽभवत् अथर्ववीरवदन् अथर्ववीरवदन् निरीक्ष्य रामम् निरीक्ष्य रामम् मुदितमनाः मुदितमनाः परमं प्रहृष्यमाणः परमं प्रहृष्यमाणः निशिचरपति संक्षयम् निशिचरपति संशयम् विदित्वा सुरगण विदित्वा सुरगणा मध्यगतो वचस्त्वरेति मध्यगतो वचस्त्वरेति इति आदित्यहृदयम्